I
नाम प्रजयादने नत्याजे नेते अमरत्मान तो परे ननाकुन्ह संभायाय सदयोगिते एकांत विज्ञान नहि दाहतार अंगीकृत्य सतां प्रसत्यमधता गर्वोऽपि निर्वापितः एषायुष्यपि सेचितं पतितया दीक्षामदीक्षामहे निर्विच्यं यदि सार्वभौम वचसा आवर्त्य वीर्यौवनं युक्तो ते तर भारतन्त्रनिधयाः नेतात्मकं मातरः अंगीकृत्य सतां प्रसत्यमधता गर्वोऽपि निर्वापितः एषायुष्यपि केचिदं पतितया दीक्षामदीक्षामहे हरि ओम।
वीर्लब्धेतिशगपिङ्गळाब्धमेषे पञ्चम्यां सितगुरुकर्कटे च लग्ने आर्द्रे वेसवजनि चैत्रमासि तस्मात् आर्द्रात्मा बहुलकृपारसेन कश्चित् निस्तन्द्रायित विषचित्तया सुमित्रानन्दित्वात् गुरुजनसेवनोत्सुकत्वात् निःसीमा किल गुणसज्जनाश्रयत्वात् श्रीरामानुजकृताज्ञया पितायम् वीर्लब्धे दिशगपिङ्गळाब्धमेषे पञ्चम्यां सितगुरुकर्कटे च लग्ने आर्द्रे वेसवजनि चैत्रमासि तस्मात् आर्द्रात्मा बहुलकृपारसेन कश्चित् निस्तन्द्रायितवृषचित्तया सुमित्रानन्दित्वात् गुरुजनसेवनोत्सुकत्वात् निःसीमाखिल गुणसज्जनाश्रयत्वात् श्रीरामानुजकृताज्ञया पितायम् प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकारोकारमकार इति अनेकदा समवर्तदेतदोमिति विमुत्वा मुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायण इति मन्त्रोपासकः वैकुण्ठमालोकं गमिष्यति त्रिदम्बरं पुण्डरीकं विज्ञानगणं तस्मात् हृदां मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणं कारूपमकार परब्रह्मो एतदर्वशिरो योधीते प्रातरधीयानो राशिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति माद्यन्दिनमादित्य विमुखो धीयान पञ्चपाक उपपादकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण साहित्यं वाप्नोति नारायण साहित्यं वाप्नोति एवं वेद इत्युपनिषत् हरिः ॐ यो नित्यमच्युतफलाम्बुजैग्मरुग्मव्यामो अतस्तरितराणि तृणायमेने अस्मद्गुरोर्भगवतोऽस्य धैकसिन्धो रामानुजस्य चरणौ शरणं प्रपद्ये यो नित्यमच्युतपदाम्बुजयुग्मरुग्मव्यामो अतस्तरितराणि तृणायमेने अस्मद्गुरोर्भगवतोऽस्य धैकसिन्धो रामानुजस्य शरणौ शरणं प्रपद्ये त्रिशमणमुदकोपस्पर्शे चतुर्थकालपानभक्तः स्यात् अहरहर्वाभैक्षमण्डीयात् औदुम्बरेभिः समित्तिरग्निं बहिचरेत् पुनर्मामयेत्विन्द्रियमित्येतेनानुवाक्येन उद्धृतपरिभूताभिरद्भिः कार्यं गृह्णीत असञ्चयवान् ष्टीभाष्यकारप्रतिगतकमहाभोगितार्क्षो महात्मा जीर्णोद्धारादिकर्म प्रकटितमयि मायादपक्ष्मादरादे तत्त्वज्ञानप्रदानं मितजनतरक्षैकदीक्षैः श्रीमान् रामानुजप्रमदनपदवीं वर्धनस्तप्रतिष्ठः ष्टीभाष्यकारप्रतिगतकमहाभोगितार्क्षो महात्मा जीर्णोद्धारादिकर्म प्रकटितमहिमायादपक्ष्मादरादे तत्त्वज्ञानप्रधानं जनमितदतजनभ्रातरक्षैकदीक्षैः श्रीमान् रामानुजार्यप्रपदनपदवीं वर्धनस्तत्रदिष्टः ठीक है।
Thank you.
Yeah.